अथ अथर्वणवेदान्तर्गत शौनकशाखोक्त मुण्डकोपनिषत् अथ शान्तिपाठः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। अथ प्रथम मुंडके प्रथमः खण्डः। ओम ब्रह्मादेवानां प्रथमः सम्बभूव विश्वस्य कर्ता भुवनस्य गोप्ता स ब्रह्म विद्यां सर्वविद्या प्रतिष्ठाम् अथर्वाय ज्येष्ठपुत्राय प्राह। अथर्वणेयां प्रवददेत ब्रह्माथर्वा तां पुरोवाचाङ्गिरे ब्रह्मविद्यां स भारद्वाजाय सत्यवाहाय प्राह भारद्वाजो अंगिरसे परावराम् शौनको ह वै महाशालो अंगिरसं विधिवत् उपसन्नः पप्रच्छ कस्मिन्नु भगवो विज्ञाते सर्वमिदं विज्ञातं भवति इति तस्मै सहोवाच द्वे विद्ये वेदितव्ये इति अस्मायत् ब्रह्मविदो वदन्ति परा च एव अपरा च तत्र अपरा ऋग्वेदो यजुर्वेदः सामवेदो अथर्ववेदः शिक्षा कल्पो व्याकरणं निरुक्तं छन्दो ज्योतिषम् इति अथ परा यया तदक्षरम् अधिगम्यते यत्तद् अद्रेश्यम् अग्राह्यम् अगोत्रम् अवर्णम् अचक्षुश्रोत्रम् तत् अपाणिपादम् नित्यं विभुम् सर्वगतं सुसूक्ष्मम् तद् अव्ययम् यद्भूतयोनिं परिपश्यन्ति धीराः यतोर्ननाभिसृजते गृह्णते च यथा पृथिव्यां ओषधयः सम्भवन्ति यथा सतः पुरुषात् केशलोमानि तथा अक्षरात् सम्भवतीह विश्वम् तपसा चीयते ब्रह्मा ततो अन्नम् अभिजायते अन्नात् प्राणो मनः सत्यं लोकाः कर्मसु चामृतम् यः सर्वज्ञः सर्ववित् यस्य ज्ञानमयं तपः तस्मादेतद् ब्रह्म नामरूपम् अन्नं च जायते इति प्रथममुण्डके प्रथमः खण्डः। अथ प्रथममुण्डके द्वितीयः खण्डः। ओम तदेतत् सत्यं मन्त्रेषु कर्माणि कवयो यानि अपश्यन् तानि त्रेतायां बहुधा सन्ततानि तानि आचरथ नियमं सत्यकामा येषवः पन्था सुकृतस्य लोके यदा लेलायते ह्यर्चिः समिध्ये हव्यवाहने तदाज्य भागावन्तरेणाहुतिः प्रतिपादयेत् श्रद्धया हुतम् यस्याग्निहोत्रम् अदर्शम् अपौर्णमासम् अचातुर्मास्यम् अनाग्रयणम् अतिथिवर्जितम् च अहुतम् अवैश्वदेवम् अविधिना हुतम् असप्तमांस्तस्य लोकान् हि नस्ति काली कराली च मनोजवा च सुलोहिताया च सुधूम्रवर्णा स्फुलिङ्गिनी विश्वरुचि च देवी लेलायमाना इति सप्तजिह्वाः एतेषु यश्चरते भ्राजमानेषु
यथा कालञ्च आहुतयो ह्याददायन् तं नयन्त्येताः सूर्यस्य रश्मयो यत्र देवानां पतिरेकोऽधिवासः ये हि तमाहुतयः सुवर्चसः सूर्यस्य रश्मिभिः यजमानं वहन्ति प्रियां वाचम् अभिवदन्त्योऽर्चयन्त्यः येष वः पुण्यः सुकृतो ब्रह्मलोकः लवाह्येते अदृढा यज्ञरूपाः अष्टादशोक्तम् अवरं येषु कर्म एतत् श्रेयो येऽभिनन्दन्ति मूढाः जरा मृत्युं ते पुनरेवापि यन्ति अविद्यायामन्तरे वर्तमानाः स्वयं धीराः पण्डितं मन्यमानाः जङ्घन्यमानाः पर्यन्ति मूढाः अन्धेनैव नीयमाना यथान्ताः अविद्यायां बहुधा वर्तमानाः वयं कृतार्थाः इति अभिमन्यन्ति बालाः यत्कर्मिणो न प्रवेदयन्ति रागात् तेनातुराक्षेण लोकाः च्यवन्ते इष्टापूर्तं मन्यमाना वरिष्ठं नान्यच्छ्रेयो वेदयन्ते प्रमूढाः नाकस्य पृष्ठे ते सुकृतेन भूत्वा इमं लोकं हीनतरं वा विशन्ति तपश्रद्धेये ह्युपवसन्ति अरण्ये शान्ता विद्वांसो भैक्ष्यचर्यां चरन्तः सूर्यद्वारेण ते विरजाः प्रयान्ति यत्रामृतः स पुरुषो ह्यव्ययात्मा परीक्ष्य लोकान् कर्मचितान् ब्राह्मणः निर्वेदमायान्नस्त्य अकृतः कृतेन तद्विज्ञानार्थं सह गुरुम् एव अभिगच्छेत् समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम् तस्मै स विद्वान् उपसन्नाय सम्यक् प्रशान्तचित्ताय शमान्विताय येनाक्षरं पुरुषं वेद सत्यं प्रोवाच तां तत्त्वतो ब्रह्मविद्याम् इति प्रथममुण्डके द्वितीयः खण्डः इति प्रथममुण्डकं सम्पूर्णम् अथ द्वितीयमुण्डके प्रथमः खण्डः ॐ तदेतत् सत्यं यथा सुदीप्तात् पावकात् विस्फुलिङ्गाः सहस्रशः प्रभवन्ते स्वरूपाः तथा अक्षराद् विविधा सौम्यभावाः प्रजायन्ते तत्र चैवापि यन्ति दिव्यो ह्यमूर्तः पुरुषः स बाह्याभ्यन्तरो ह्यजः अप्राणो ह्यमनः शुभ्रो हि अक्षरात् परतः परः एतस्माज्जायते प्राणो मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी अग्निर्मूर्धा चक्षुषी चन्द्रसूर्यौ दिशः श्रोत्रे वाग्विवृत्ताश्च वेदाः वायुः प्राणो हृदयं विश्वमस्य अध्यां पृथिवी ह्येष सर्वभूतान्तरात्मा तस्मादग्निः समिधो यस्य सूर्यः सोमात् पर्जन्यः ओषधयः पृथिव्यां पुमान् रेतः सिञ्चति योषितायां बह्वीः प्रजाः पुरुषात् सम्प्रसूताः तस्मादृचः सामयजूगं दीक्षा यज्ञाश्च सर्वे क्रतवो दक्षिणाश्च संवत्सरश्च यजमानश्च लोकाः सोमो यत्र पवते यत्र सूर्यः तस्माच्च देवा बहुधा सम्प्रसूताः साध्याः मनुष्याः पशवो वयागुंसि प्राणापानौ व्रीहियवौ तपश्च श्रद्धा सत्यं ब्रह्मचर्यं विधिश्च सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त होमाः सप्त इमे लोकाः येषु चरन्ति प्राणाः गुहाशया निहिता सप्त सप्त अतः समुद्रा गिरयश्च सर्वे अस्मात् स्यन्दन्ते सिन्धवः सर्वरूपाः
अतश्च सर्वा ओषधयो रसश्च येनैष भूतैः तिष्ठते ह्यन्तरात्मा पुरुषः एवेदं विश्वं कर्म तपो ब्रह्म परामृतम् एतद्यो वेद निहितं गुहायां सो अविद्याग्रन्थिं विकरतीह सौम्य इति द्वितीयमुण्डके प्रथमः खण्डः। अथ द्वितीयमुण्डके द्वितीयः खण्डः। ॐ आविस्सन्निहितं गुहाचरं नाम महत्पदम् अत्र एतत् समर्पितम् येजत् प्राणन्निमिषश्च यथेतज्जानथा सत् असत् वरेण्यं परं विज्ञानात् यद्वरिष्ठं प्रजानां यदर्चिमत् यत् अनुभ्यो अणुच यस्मिन् लोकाः निहिताः लोकिनश्च तदेतत् अक्षरं ब्रह्म सः प्राणः तत् वाङ्मनः तदेतत् सत्यं तदमृतं तत् वेद्धव्यं सौम्य विद्धि धनुर्गृहीत्वा औपनिषदं महास्त्रं शरं हि उपासा निशितं सन्धयेत आयम्य तद्भावगतेन चेतसा लक्ष्यं तदेवाक्षरं सौम्य विद्धि प्रणवो धनुः शरो ह्यात्मा ब्रह्म तल्लक्ष्यमुच्यते अप्रमत्तेन वेद्धव्यं शरवत् तन्मयो भवेत् यस्मिन् द्यौः पृथिवी चान्तरिक्षम् ओतं मनः सह प्राणैश्च सर्वैः तमेवैकं जानथ आत्मानम् अन्या वाचो विमुञ्चथ अमृतस्य एष सेतुः अराह इव रथनाभौ संहता यत्र नाड्यः सह एषोऽन्तश्चरते बहुधा जायमानः ॐ इति एवं ध्यायथ आत्मानं स्वस्ति वः पाराय तमसः परस्तात् यः सर्वज्ञः सर्ववित् यस्य एष महिमा भुवि दिव्ये ब्रह्मपुरे हि एष व्योम्न्यात्मा प्रतिष्ठितः मनोमयः प्राणशरीरनेता प्रतिष्ठितो अन्ये हृदयं सन्निधाय तद्विज्ञानेन परिपश्यन्ति धीराः आनन्दरूपम् अमृतं यद्विभाति भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि तस्मिन् दृष्टे परावरे हिरण्मये परे कोशे विरजं ब्रह्म निष्कलं तत्शुभ्रं ज्योतिषां ज्योतिः तद्यदात्मविदो विदुः न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वम् इदं विभाति ब्रह्म एव इदम् अमृतं पुरस्तात् ब्रह्म पश्चात् ब्रह्म दक्षिणतश्च उत्तरेण अधश्च ऊर्ध्वं च प्रसृतं ब्रह्म एव इदं विश्वम् इदं वरिष्ठम् इति द्वितीयमुण्डके द्वितीयः खण्डः इति द्वितीयमुण्डकं सम्पूर्णम्। अथ तृतीयमुण्डके प्रथमः खण्डः। ॐ द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्वजाते तयोरन्यः पिप्पलं स्वादु अत्ते अनश्नन् अन्यो अभिचाकशीति समाने वृक्षे पुरुषो निमग्नो अनीशया शोचति मुह्यमानः जुष्टं यदा पश्यति अन्यमीशम् अस्य महिमानम् इति वीतशोकः यदा पश्यते रुक्मवर्णं कर्तारमीशं पुरुषं ब्रह्मयोनिं तदा विद्वान् पुण्यपापे विधूय निरञ्जनः परमं सौम्यमुपैति प्राणो ह्येष यः सर्वभूतैर्विभाति विजानन् विद्वान् भवतेनातिवादी आत्मक्रीडः आत्मरतिः क्रियावान् एष ब्रह्मविदां वरिष्ठः
सत्येन लभ्यः तपसा हि एष आत्मा सम्यक् ज्ञानेन ब्रह्मचर्येण नित्यम् अन्तःशरीरे ज्योतिर्मयो हि शुभ्रो यं पश्यन्ति यतयः क्षीणदोषाः सत्यम् एव जयते न अनृतम् सत्येन पन्था विततो देवयानः येनाक्रमन्ति ऋषयो हि आप्तकामाः यत्र तत्सत्यस्य परमं निधानम् बृहच्च तद्दिव्यमचिन्त्य रूपम् सूक्ष्माच्च तत्सूक्ष्मतरं विभाति दूरात् सुदूरे तदिहान्तिके च पश्यत्सि हैव निहितं गुहायाम् न चक्षुषा गृह्यते नापि वाचा नान्यैर्देवैः तपसा कर्मणा वा ज्ञानप्रसादेन विशुद्धसत्त्वः ततस्तु तं पश्यते निष्कलं ध्यायमानः येषोऽनुरात्मा चेतसा वेदितव्यो यस्मिन् प्राणः पञ्चधा संविवेश प्राणैश्चित्तं सर्वमोतं प्रजानां यस्मिन् विशुद्धे विभवति एष आत्मा यं यं लोकं मनसा संविभाति विशुद्धसत्त्वः कामयते यांश्च कामान् तं तं लोकं जयते तांश्च कामान् तस्मात् आत्मज्ञं हि अर्चयेत् भूतिकामः इति तृतीयमुण्डके प्रथमः खण्डः। अथ तृतीयमुण्डके द्वितीयः खण्डः। ॐ सवेद एतत् परमं ब्रह्म धाम यत्र विश्वं निहितं भाति शुभ्रम् उपासते पुरुषं ये हि अकामाः ते शुक्रम् एतत् अतिवर्तन्ते धीराः कामान् यः कामयते मन्यमानः सः कामभिः जायते तत्र तत्र पर्याप्तकामस्य कृतात्मनस्तु इहैव सर्वे प्रविलीयन्ति कामाः नायमात्मा प्रवचनेन लभ्यो न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्यो तस्यैष आत्मा विवृणुते तनूगं स्वाम् नायमात्मा बलहीनेन लभ्यः न च प्रमादात् तपसो वाप्यलिङ्गात् एतैरुपायैः यतते यस्तु विद्वान् तस्यैष आत्मा विशते ब्रह्मधाम सम्प्राप्त्येनं ऋषयो ज्ञानतृप्ताः कृतात्मानो वीतरागाः प्रशान्ताः ते सर्वगं सर्वतः प्राप्य धीराः युक्तात्मानः सर्वं एवाविशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगात् यतयः शुद्धसत्त्वाः ते ब्रह्मलोकेषु परान्तकाले परामृताः परिमुच्यन्ति सर्वे गताः कलाः पञ्चदश प्रतिष्ठा देवांश्च सर्वे प्रतिदेवतासु कर्माणि विज्ञानमयश्च आत्मा परे व्यये सर्वः एकीभवन्ति सर्वे एकीभवन्ति यथा नद्यस्यन्दमाना समुद्रे अस्तं गच्छन्ति नामरूपे विहाय तथा विद्वान् नामरूपात् विमुक्तः परात् परं पुरुषमुपैति दिव्यम् स यो ह वै तत्परमं ब्रह्म वेद ब्रह्म एव भवति नास्य अब्रह्मवित् कुले भवति तरति शोकं तरति पाप्मानं गुहाग्रन्थिभ्यो विमुक्तो अमृतो भवति तदेतदृचा अभ्युक्तं क्रियावन्तः श्रोत्रिया ब्रह्मनिष्ठाः स्वयं जुह्वत एकर्षिं श्रद्धयन्तः तेषाम् एव एतां ब्रह्मविद्यां वदेत शिरोव्रतं विधिवत् यैस्तु चेर्णम् तदेतत् सत्यं ऋषिः अङ्गिराः पुरोवाच न एतद् अचेर्नव्रतो अधीते नमः परमर्षिभ्यो
నమః పరమర్షిభ్యః इति तृतीयमुण्डके द्वितीयः खण्डः इति तृतीयमुण्डकं सम्पूर्णम् इति शान्तिपाठः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति नः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांतिः इति अथर्ववेदीय शौनक शाखोक्त ముండకోపనిషత్ సమాప్త। అథర్వణ వేదంలో శౌనక శాఖలో 3 అధ్యాయములు 6 ఖండములుగా 64 మంత్రములుగా గల ముండకోపనిషత్తు సంపూర్ణమైనది। హరి ఓం తత్సత్।